नमः। दशकं 71 केसिवधः व्योमासुरवधः च। यत्नेषु सर्वेष्वपि नावकेसी केसी सबेजेसी दुरिष्टबन्धुः त्वं सिन्धुजा अवाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतो अभिरुक्षैर्नादैः समुद्वेजितः सर्वलोकः भवद्विलोकावति गोपवाटीं प्रमर्द्य पापः पुनरापदत्वां दाक्ष्यार्पिताङ्ग्रेस्तव दाक्ष्ययेष शिक्षेपवक्षो भुवि नामपादं भृगोः पदाघातगतां निशम्य स्वेनाभिसख्यं तदितीव मोहात् प्रपञ्चयन्यस्य कुराञ्चलं त्रागमुं च शिक्षेपितदूरदूरं सम्मूर्छितो अभिह्यति मूर्छितेन क्रोधोष्मणा खादितुमादृतस्त्वां त्वं वाहदण्डे कृतदीच्यवाहादण्डं न्यतास्तस्य मुखे तदानीं तद्वृद्धिर्द श्वसनो गतासुः सप्ती भवन्नभ्य यमैक्यमागात् आलम्बमात्रेण पशोषुराणां प्रासादके नूत्न इवाश्वमेधे कृते द्वया हर्षवसात् सुरेन्द्रास्त्वां दुष्टुवुः केशवनामधेयं कंसाय ते सौरिसुतस्त्वमुक्त्वा तं तत्त्वदोक्तं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो अभूः गता अपि गोपैः सह काननान्ते नीलायनक्रीडनलोलुपं त्वां मयात्मजः प्राबदुरन्तमायो व्योमापितो व्योमसरोपरोति सचोरबालायितवल्लभेषु सोरायितो गोपसी सूनपशुञ्च गुहासु कृत्वा पितते शिलाभिस्द्वाय च भुक्त्वा परिवर्तितो अभूत् एवं विधैश्चाद्भुतकेलिभेदैरानन्दमूर्छामतुलां व्रजस्य पते पते नूतनयन्न सीमां परात्मरूपिन् पवनेशपायाः। दशकं 72 अक्रूर आगमनम्। कंसोऽत नारदगिरा व्रजवासिनं त्वाम् आकर्ण्यदीर्हृदयः हि कान्तिनेयम् आहूय कार्मुकमकचलतो भवन्तम् आनेतुमेन महिनो दहिनाथसायिन् अक्रूर एष भवतङ्घ्रिपरच्छिराय त्वद्दर्शनाक्षममनागा क्षितिबालपीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिपूरितरं पपार सोऽयं रथेन सुकृती भवतो निवासं गच्छन्मनोरथगणां स्त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पतिन किञ्चिदपि व्यजानात् द्रक्ष्यामि वेद शतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते सकलु मां क्वनु वीक्षित स यादित्तं निनाय स भवन्मयमेव मार्गं भूयः क्रमादपि विशन् भवदङ्घ्रिभूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यं
आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापनपङ्कजाक्ष पश्यन्नवन्दत भवत् विहृदिस्थलानि पांसुष्ववेष्टत भवच्चरणाङ्गितेषु किं ब्रूमहे बहुजना हि तथा अभिजाता एवं तु भक्तितरला विरला परात्मन् सायं सगोपभवनानि भवच्चरित्र गीतामृत प्रसृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोह्यमानो गच्छन् भवत्भवनसन्निधिमन्वयासीत् तावत्तदर्श पशुदोषविलोकलोकं विलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भुवन् भवन्तमयमग्रजवन्तमन्तर् ब्रह्मानुभूतिरस सिन्धुमिवोत्वमन्तं सायन्दनाप्लवविशेषविविक्तगात्रौ तौ पीतनीलरुचिराम्बरलोपनीयौ नादिप्रभञ्जधृतभूषणचारुवेषौ मन्दस्मितार्द्र वदनौ संयुवां ददर्श दूरात्रदास्तमवरुह्य नमन्तमेन मुत्ताप्य भक्तकुलमौलिमतोपगूहन् हर्षान्विताक्षरगिरा कुचलानुयोगी पाणिं प्रगृह्य सबलोदगृहं निनेत नन्देन सागममिता तरमर्शयित्वा तं यादवं तदुदितां निशमय्यवार्तां गोपेषु भूपतिनिदेशगतां निवेद्य नानागताभिरिगतेन निसामनैषु चन्द्रागृहे किमुत चन्द्रबकाहृत्केतु गृहेनु राधागृहेनु भवने किमु मैत्रविन्दे दूर्दो विलम्बत इति प्रमदाद्भिरुच्चै रासङ्गितो निशिमरुत्पुरनाथ पायाः दशकं 73 भगवतः मथुरापुर यात्रा निशमय्यतवादयानवार्ता वृषमार्ताः पशुपालपालिकास्ताः किमितं कदन् विधीमाः समवेदाः परिदेविधान्यकुर्वन् करुणानिधिरेशनन्दसूनुः गतमस्मान् विसृजेतनन्यनाथाः पतनः किमु दैवमेवमासि तिथितास्त्वत्कगतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पितरा निजमित्रमण्डलैश्च परितापपरं निदम्बिनीनां समयश्यिन् व्यमुचः सकायमेघम् अचिरातुभयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्री अमृताम्बुनिधौ निमज्ज्यष्ये घृतमित्याश्वसितावधूरकाशीः सविषादपरं सयाञ्चमुच्चै रतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशि पादयन्नपाङ्गान् सफलो अक्रूररतेन निर्गतो अभूः अनसा बहुलेन वल्लभानां मनसा सानुगतो अथ वल्लभानां वनमार्तमृगं विषण्णवृक्षं समतीतो यमुनातटीमयासीः नियमाय निमज्जवारिणी त्वाम् अभिवीक्ष्यादरते अभिकान्तिनेयः विवशो अजनिः किन्विदं विभोस्ते ननु चित्रं तव लोकनं समन्दात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वामपरमं भुजङ्गभोगे
अरिकम्बुकताम्बुजैः स्फुरन्तं सुरसिद्धौकरीतमालुलोके स तदा परमास्स सळक्यसिन्धौ मिनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोरनुवृत्त्या पुलकावृतो ययौ त्वां किमुचीतलिमा महान् जले यत् पुलको असाविधि चोतिदेन तेन अधिहर्षनिरुद्धरेण सार्धं रतवासी पवनेश पाहि मां तम्. दशकं 74 भगवतः मथुरापुरी प्रवेशः. सम्प्राप्तो मधुरां दिनार्तविगमे तत्रान्तरस्मिन् वसन् आरामे विहिदास नः सखिजनैर्यातः पुरीमीक्षितुं प्राभो राजपदं शिरश्रुतिये धृतव्या लोककौतूहल स्त्रीपुंसोऽत्यदगण्य पुण्यनिगलैराकृष्यमाणोऽनु किं तत्पादद्युतिवद्राग तुदिवत्सराग सुभगात् स्वन्मूर्तिवत्योषितः सम्प्राप्ता विलसत्पयोदररुचो लोलाभवद्दृष्टिवत् आरण्यस्त्वदूरस्थलीवदयिते मन्दस्मितप्रौढिवन् नैर्मल्योल्लसिताः कचौकरुचि वक्त्राजत्कलापाश्रिताः दासामाकलयन्नपाङ्गवलनैर्मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् अस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सत्यस्तस्य करेण शीर्षमहृताः सोऽप्यापपुण्यां गतिं भूयो वायकमेघमायतमतिं दोषेण वेषोचितं दास्वांसं स्वपतं निनेतसुकृतं वो वेदजीवात्मनां मालाभिः स्तबकैः स्तवैरभि पुनर्मालाकृता मानितो भक्तिं तेन वृतां निदेशितपरां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पति पुनर्दृष्ट्वा अङ्गरागे तया दत्ते साधु किलाङ्गराग मदतास्तस्या महान्तं हृदि चित्तस्तां रुजुता मदप्रदयितुं गात्रे अभितस्या स्फुटं गृह्णन् मञ्जुकरेण दामुदनयस्तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नाद्यन्तपापा जना यत्किञ्चित् तदते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं कृष्णानः कुसुमानि किञ्चन तथा मार्गे निबद्धाञ्जलिर्नादिष्टं पतहायतो अद्य विपुलामाद्यं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन्नालेपदर्त्या पदार्थ्यादया दूरात् कातरया निरीक्षित सतिस्त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागममः हर्षोल्लसद्देवकी वक्षोज प्रगलत्पयो रसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डचालां व्रजन् माधुर्येण नु तेजसानुपुरुषैर्दूरेण तत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः प्रागृह्णाः समरोपयः किल समाग्रांक्षी
रपाङ्क्षीरपि स्वः कं क्षपणोत्सवस्य पुरतः प्रारम्भदूर्योपमशापत्वं समहात्वनिस्तव विभो देवानरो माञ्चयत् कंसस्यापि च वेपदुस्तनुदितः कोदण्डकण्ठद्वयी चण्डाप्याहतरक्षी पूरुष रवैरुत्कूलितो अभूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पतं प्रविशरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं केतं वदन् प्रस्वपन् नानन्दन्नवतार कार्यघटनात्वा ते स संरक्ष माम्. दशकं 75 कंसवधः. प्रातः सन्द्रस्तभोज क्षितिपतिवचसा प्रस्तुते मल्लदूर्ये संगे राज्ञां च मञ्जानभिय कुशिगते नन्दगोपे अभिहर्म्यं कंसे सौदातिरूढे त्वमपि सह बलः सानुगच्चारुवेषो रङ्गद्वारं गतो अभूः कुपितकुवलया पीठनागावलीटं पापिष्टाभिः मार्गादृतमिति वचसा निष्ठुरकृतबुद्धे रम्भष्टस्य प्रणोदाततिगज वजुषा अस्तिना गृह्यमाणः केलीमुक्तोऽत गोपीकुशकलशशिरस्पर्तिनं कुम्भमस्य व्याहत्यालीयतास्त्वं चरणभुवि पुनर्निर्गतो वल्कुहासी हस्तप्राप्योऽभ्यगम्यो जडिति मुनिजनस्येव धावन् गजेन्द्रं क्रीटन्नापात्य भूमौ पुनरपि पदतस्तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलकमहित महामौक्तिकान्यात्ममित्रे प्रातास्त्वं हारमेभिर्ललितविरचितं राधिकायै दिशेति गृह्णानं धनतमं सेयुतमतहलिना रङ्गमङ्गाविसन्तं त्वां मङ्गल्याङ्गभङ्गीर बसहृतमनोलोचना वीक्ष्यलोकाः हंहो धन्योऽनुनन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्ये क्षणाः समस्त्रिजगति वयमेवेति सर्वे सशंसुः पूर्णं ब्रह्मैव साक्षान्निरवधि परमानन्द सान्द्रप्रकाशं गोपेषु त्वं व्यलासीर्न खलु बहुजनैस्तावता वेदितो अभूः दृष्ट्वा अतत्त्वां ततेदं प्रथममुपगते पुण्यकाले जनौकाः पूर्णानन्दा विभावा सरसमपि च कुस्त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिवेते जडजडितिमितो मुष्टिपादादिरूक्षम् उत्पादापादनाकर्षण विविधर्णनान्यासतां तत्र चित्रं मृत्योः प्रागेव मल्ल प्रभुरगमतयं
भूरिसोपन्तमोक्षान् हादिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्तरितमिति जने भाषमाणे तदानीं चाणूरं तं करोद्ब्राह्मणविकलतसुं बोधयामासितोर्व्यां पिष्टो अभून्मुष्टिकोऽपि धृतमतहलिना नष्टशिष्टैर्तदावे कंसः संवार्य दूर्यं कलमतिरविदन् कार्यमार्यान् पित्रोंस्तान् आगन्तुं व्याप्तमूर्धेस्तव च समशिष्टुरमुत्सारणाय रुष्टो दुष्टोऽग्निभिस्त्वं गरुड इव गिरिं मञ्चन्नुतञ्चत् कट्कव्यावल्कतुः सङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिं सत्योनिष्टभीष्टसन्धिं भुवि नरपतिमाबात्य तस्योपरिष्टात् त्वययापाद्ये तदैव त्वदुपरिपतिता नागिनां पुष्पवृष्टिः किं किं ब्रूमस्ततानीं सततमपि भिया त्वत्कथात्मा सभेजे सायुज्यं त्वत्पदोत्ता परमपरमियं वासनाकालनेमे तद्भ्रातॄ नष्टभिष्टवा धृतमदपितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामतानैः भक्तानामुद्दमच्चोत्तव मम रघुरोराप्तनीतिं सहायं लब्ध्वा दुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् दशकं 76 उद्धव दौत्यं गत्वा सान्दीपनिमत च दुःषष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सहमुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनाथाहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यं स्मृत्वा पशुदृशः प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवसः प्राहिणोरुद्धवं तं किञ्चामुष्मै परमसुहृते भक्तवर्याय दासां भक्तयुत्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रतिमभिषुणं गोकुलं प्राप्य सायं त्वत्वार्ताभिर्बहुसर मया मासनन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरतं सङ्गिताः पङ्कजाक्ष्या श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्याः समीयुः दृष्ट्वा चैनं तदुपमलसत् वेशभूषाभिरामं स्मृत्वा तव विलसितान् उच्चकैस्तानि तानि रुद्धालाभाः कथमपि पुनर्गद्गतां वासमूसुः सौजन्यादीन् निजपरपितामपयलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशाम् आहरेनादपायाः आश्लेषाणाममृतवपुषो
हन्तते सुम्बनाना मुन्मातानां गुहकवचसां विस्मरेत् कान्तकावा रासक्रीडालुलितललितं विस्लत केशपासं मन्दोद्भिन्नसस्रमजलगणं लोभनीयं त्वदङ्गं कारुण्याब्दे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मातात् भुवनमदन तत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवसनैराकुला गोपिकास्तास् तत्सन्देशैः प्रकृतिमनयत् सो अत विज्ञानगर्भैः भूयस्ताभिर्मुदितमदिभिस्त्वन्मयी बिर्वधूभिस्तत्तत्त्वार्था सरसमनयत् कानिचित्वासराणि त्वत्प्रोत्कानैः सहितमनिशं सर्वतो गेहकृत्यं त्वत्त्वार्थैव प्रसरतिमित सैव सोत्स्वापलाभाः चेष्टाः प्रायस्त्वदनुहृदयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहतधिकं विस्मयादुत्तवो अयं राधाया मे प्रियतममिदं मत्प्रियैवं प्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्यात्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थं वातैररमयदयं त्वत्प्रियामुत्पलाक्षीं येष्यामित्रागनुपगमनं केवलं कार्यपारात् विश्लेषे अविस्मरणदृढ दासं भवान् मा अस्तु केतः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोग तुल्यो वः स्यादिति तव गिरा सो अकरोन् निर्व्यतास्ताः एवं भक्ति सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघै किमिह तपसा गोपिकाभ्यो नमो अस्तु इत्यानन्दाकुलमुपगतं गोकुलादुत्तमं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयोगात्। दशकं 77 उपश्लोक उत्पत्तिः जरासन्ध आदियुद्धं च सैरन्त्र्यास्तदनुचिरं स्मरादुराय यातो अभूसुललितमुद्दमेन सार्धम् आवासं तदुपगमोत्सवं सदैव ध्यायन्त्याः प्रतिदिनवाससज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमथसम्प्रमकम्प्रभयोदरां विविधमाननमातदतीं मुदा रहसितां रमयाञ्चकृषे सुखं पृष्टावां पुनरसाववृणोत्वरागी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विधीवतेऽद्भुत एव कामं सामीप्यमस्त्वनि च मिथ्यभिना ब्रवीत् किम् ततो भवान् देवनिशासु कासुचिन् मृगीदृशं तां निभृतं विनोदयन् अतादुपश्लोक इति श्रुतं सुतं स नारदात् सात्वत तन्त्रविद्वपौ अक्रूरमन्दिरमितो अथ बलोत्तवाप्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन येनं विसृज्य विपिनागतपाण्डवेय वृद्धं विमेदित तथा धृतराष्ट्रचेष्टां
विकाताज्जामातु परमसुहृतो भोजन्परुदे जरासन्धे रुन्दत्यनवधि वृषान्ते अथ मधुरां रतात्यैर्द्योर्लब्धैः गति भयबलस्त्वं बलयुतस्त्रयोविंशत्यक्षौहिणी तदुपनीतं समकृताः पत्तं बलादतपलेन फलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचितैनं निःशेषदिग्जय समाहृतविश्वसैन्यात् गो अन्यस्ततो हि बलपौरुषवांस्तदानीं भग्नः स लग्नहृदयो अभिनृपै प्रणुन्नो युद्धं त्वया व्यतीतषोडशकृत्वैवम् अक्षौहिणी शिव शिवास्य जगन्तविष्णो सम्भूय सैकनवदि त्रिशतं तदानीम् अष्टादशे अस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरो अत यवनं यवनद्रिकोट्या द्वष्ट्रा विदाप्य पुरमासुपयोधिमध्ये तत्र अतयोगफलतः स्वजनाननैष्यूः पत्यां तं पद्ममाली सकित इव परान्निर्गतो तावमानो म्लेच्छेसेनानुयातो वदसुकृत विहीनेन शैलेन्यलैषीः सुप्तेनाङ्ग्याहतेन कृतमतमुसुकुन्देन भस्मीकृते अस्मिन् गोपायास्मै गुहान्ते सुललितवपुषा दस्तिषे भक्तिभाजे ऐक्ष्वाको अहमविरक्तो अंस्य किल नृपसुखे त्वत्परसादैककाङ्क्षी हा देवेति स्तुवन्तं वा विददिषु तं निःस्पृहं वीक्ष्य हृष्यन् मुक्ते स्तुल्याञ्च भक्तिं तुत सकलमलां मोक्षमप्यासु तत्त्वा कार्यं हिंसा विशुद्ध्यै तप इति च तथा प्राप्तलोकप्रतीत्यै तदनु मधुरां गत्वा हत्वा समूं यवनागृतां मगधपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयं दर्पायास्मै प्रदाय पलायितो जलधिनगरीं यातो वातालयेश्वर पाहि माम्। दशकं 78 द्वारकावासः रुक्मिणी सन्देश प्राप्ति च त्रिदशवर्तकिवर्तितकौशलं त्रिदशदत्तसमस्तविभूतिमत् जलधिमध्यगतं त्वमभूषयो नवपुरं वपुरञ्चितरोचिषा तदुषिरेवत भूपृतिरेवतीं हलभृते तनयां विधि शासनात् महितमुत्सवघोषमपूपुष समुदितैर्मुदितैः सह यादवैः अथ विदर्पसुतां खलु रुक्मिणीं पर्णयिनीं त्वयि देवसहोदरः स्वयमधिसत चेति महीभुजे स्वतमसा तमसाधुमुपाश्रयन् शिरधृतप्रणया द्वैपालिका सपदि काङ्क्षितभङ्गसमाकुला तव निवेदयितुं द्विजमादिशत् स्वकथनं कथनङ्गविनिर्मितं द्विजसुतो अपि च दूर्णमुपाययौ तव पुरं हि दुराशदुरासतं मुदमवाप च सादरपूजितः स भवता भवतापहृता स्वयं स च भवन्मवोचनकुण्ठिते कुण्ठिने नृपसुता खलु राजधिरुक्मिणी त्वयि समुत्सुकया निजधीरता रहितया हितया प्रहितो अस्म्यहं
तव हृता अस्मि पुरवै गुणैरहं हरति मां किल चेति नृपो अतुना अयि कृपालय पालय मामिति प्रजगते जगदेग पदे दया अचरणां यदि मां त्वमुपेक्षसे सपदि जीवितमेव जहाम्यहम् इति गिरा सुतनोरददो नोत्पृशं सुहृदयं हृदयं तव कातरम् अकथयस्त्वमदैनमये सखे तदधिका मम मन्मथवेदना नृपसमक्षमुपेत्य हराम्यहं तदयितां दयितामसि सेक्षणां प्रमुदितेन च तेन समं ददा ततगतो लघुकुण्टिनमेयिवान् गुरुमरुत्पुरनायक मे भवान् विदनुतां दनुतामखिलापदाम्. दशकं 79 रुक्मिणी हरणं. बलसमेत बलानुगतो भवान् पुरमगाहत भीष्मगमानितः द्विजसुतं तदुपागमवादिनं धृतरसा तरसा प्रणनामसा भुवनकान्तमवेक्ष्य भवत्वपूर् नृपसुतस्य निशम्य च चेष्टितं विपुलखेदजुषां पुरवासिनां सरुदितैरुदितैरकमन्निशा तदनु वन्दितुमिन्दुमुखी शिवां विहितमङ्गलभूषणबासुरा निरगमद्भवतर्पितजीविता स्वपुरतः पुरतः सुपटावृता कुलदूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य ससादरं मुहुरयाचत तत्पदपङ्कजे निपतिता पतितां तव केवलं समवलोककुतूहलसङ्कुले नृपकुले निवृत्तं द्वयि च स्थिते नृपसुधा निरकाद्गिरिजालयात् सुरुचिरं रुचिरञ्जित दिङ्मुखा भुवनमोहनरूपरुचादरा तथा विवशिता किल राजकदम्बया तवपि देवकटाक्षविमोक्षणैः प्रमदया मदयाञ्च कृशे मनाक् कनुगमिष्यसि चन्द्रमुखीदितां सरसमेद्य करेण हरन्क्षणात् समधिरोप्य रतं त्वमपाहृता भुवि ततो विततो निनतो द्विषां क्वनुगतः पशुपाल इति कृता कृतरणा यदुपिच्छजिता नृपाः न तु भवानुतसाल्यतदैरहो पिशुनकैः सुनकैरिव केसरी तदनु रुक्मिणमागतमाहवे वदमुपेक्ष्य निपत्य विरूपयन् कृतमदं परिमुष्य बलोक्तिभिः पुरमया रमया सह कान्तया नवसमागममलज्जितमानसां प्रणयकौतुकजृम्भितमन्मतां हरमयः खलु नाथयता सुखं रहसितां हसितां सुलसन्मुखीं विविधनर्मभिरेव महर्निशं प्रमदमाकलयन् पुनरेगता ऋजुमते किल वक्रगिरा भवान् वरदनो रदनो दधिलोलतां तदधिकैरतलालनकौशलैः प्रणयिनीमधिकं सुखयन्निमाम् अयि मुकुन्द भवच्चरितानिनः प्रगदतां गदतान्तिमपाकुरु. दशकं 80 स्यमन्तक उपाख्यानम्. सत्राजितस्त्वमदलुप्तवदर्कलक्तं दिव्यं स्यमन्तकमणिं भगवन्नयासीः
तत्कारणं बहुविधं मम पाति नूनं तस्यात्मजां त्वयिरतां चलतो विवोढुम् अदत्तं तं दुप्यं मणिवरमणि नाल्पमनसा प्रसेनस्तत्प्राता कलभुविवहन् प्राप मृगयाम् अहन्नेनं सिंहो मणिमगसी मां सभ्रमवसात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ततिवान् सशंसुः सत्राजित्किरमनु जनास्त्वा मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञो अभि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो अबूः कपिगुहां भवन्तमविदर्कयन्नदिवयाः स्वयं जाम्बवान् मुकुन्दचरणं हिमां कैहरोत्तुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यतितभक्तचूडामणिः बुद्ध्वा अथ तेन दत्तां नवरमणीं वरमणिं च परिगृह्णन् अनुगृह्णन् नमुमाकाः सपति च शत्राजिते मणिं प्राता तदनु सकलो व्रीलालोलो विलोलविलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अतितमणिना दुप्यं लभ्यं समेद्य पवानपि प्रमुदितमनास्तस्यै वादान्मणिं गहनाशयः म्रीलाकुलां रमयति द्वयी सत्यभामां कौन्तेयदाह कथयात कुरून् प्रयाते ही कान्तिनेयकृतवर्मगिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार शोकात् गुरूनुपगतामवलोक्य कान्तां हत्वा धृतं शतधनुं समहर्षयस्तां रत्ने सशङ्कैव मैथिलकेहमेत्य रामो गतां समसिशिक्षितदार्द्रराष्ट्रम् अक्रूरयेष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य योजहिंसाम् अक्रूरतो मणिमनान् कृतवान् पुनस्त्वं तस्यैव भूतिमुपदातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः स हि कान्तिनेयस्तस्यैव कापदमतिः गतमीश जाता विज्ञानवान् प्रसमवानहमित्युदीर्णं गर्वं ध्रुवं समयितुं भवता कृतैव वादं यातं भयेन कृतवर्मयुतं पुनस्त माहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिताय दुष्यन् भामाकुचान्तरशयः पवनेशपायाः सर्वत्र